ॐ श्रीगुरुभ्यो नमः ॐ श्रीमात्रे नमः हरिः ॐ अथ भद्रगिरिपति भद्रगिरिपतिश्रीरामचन्द्रमङ्गलाशासनम् मङ्गलं कौसलेन्द्राय महनीयगुणात्मने चक्रवर्तितनुजाय सार्वभौमाय मङ्गलं वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलं विश्वामित्रान्तरङ्गाय मिथिलानगरीपतेः भाग्यानां परिपाकाय भव्यरूपाय मङ्गलं पितृभक्ताय सततं भ्रातृभिस्सह सीतया वन्दिताखिललोकाय रामभद्राय मङ्गलं च्यत्तसाकेतवासाय चित्रकूटविहारिणे सेव्याय सर्वयमीनां धीरोदाराय मङ्गलम् सौमित्रिणा च जानक्या चापबाणसिधारिणे संसेव्याय सदा भक्त्या स्वामिने मम मङ्गलं दण्डकारण्यवासाय खण्डितामरशत्रवे गृध्रराजाय भक्ताय मुक्तिदायास्तु मङ्गलं सादरं शबरी दत्ता फलमूलाभिलाषिने सौलभ्यपरिपूर्णाय सत्त्वोद्रिक्ताय मङ्गलं हनुमत्समवेताय हरीशाभीष्टदायिने वालीप्रमथनायस्तु महाधीराय मङ्गलं श्रीमते रघुवीराय सेतोल्लङ्घितवसिन्धवे जितराक्षसराजाय रणधीराय मङ्गलम् विभीषणकृते प्रीत्या लङ्काभीष्टप्रदायिने सर्वलोकशरण्याय श्रीराघवाय मङ्गलम् असाध्यनगरीं दिव्यामभिषिक्ताय सीतया राजाधिराजराजाय रामभद्राय मङ्गलं भद्राचलनिवासाय भद्राय परमात्मने जानकी प्राणनाथाय रामचन्द्राय मङ्गलम् श्रीसौम्यजामातृमुनेः कृपयास्मानुपेयुषे महते मम नाथाय रघुनाथाय परैर्मदाचार्य मङ्गलाशासनपरैर्मदाचार्यपुरोगमैः सर्वैश्च पूर्वैराचार्यै सत्कृतायास्तु मङ्गलं रम्यजा मातृमुनिना मङ्गलाशासनं कृतं त्रैलोक्याधिपतिं श्रीमान् करोतु मङ्गलं सदा कायेन वाच मनसीन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि इति श्रीवरवरमुनिस्वामीकृतश्रीभद्रगिरिराममङ्गलाशासनं सम्पूर्णं हरिः ॐ तत्सत्